वार्ताप्रसारणे आदौ प्रमुखवार्ताः। रशिया अथ ऑस्ट्रिया इत्येतयोः देशयोः सफलयात्रायाः अनन्तरं प्रधानमन्त्री नरेन्द्रमोदी अद्य स्वदेशं प्रत्यागच्छेत्। प्रधानमन्त्री ऑस्ट्रिया यात्राम् ऐतिहासिकीं संसूचितवान्। शीर्षन्यायालये नीट परीक्षा प्रकरणे न्यायमूर्तिनः चन्द्रचूडस्य पीठम् अद्य कुर्यात् वादश्रवणम्। केन्द्रप्रशासनेन प्रकरणेऽस्मिन् स्वीयं कथ्यं समर्पितं। तत्र कथितं यत् बृहत् स्तरे अनियमिततायाः संकेतः नास्ति। अरविन्द केजरीवालस्य याचिकायां दिल्ल्युच्चन्यायालये वादश्रवणम् अद्य। केजरीवालेन कृतं मदिरा नीतिगतोत्कोच प्रकरणे प्रवर्तननिदेशालयीय निगडनादेशे समाह्वानम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां प्रख्यातैः अर्थशास्त्रिभिः सह संवादं कुर्यात्। आगामिने अर्थसङ्कल्पपत्राय असौ परामृशेत्। जुलै मासस्य 23 दिनाङ्के ऐषमः अर्थसङ्कल्पपत्रं प्रस्तुतं भविष्यति। उत्तरप्रदेशस्य पीलीभीतजनपदे जलप्लवकारणात् हाहाकारः। गृहेषु जलौघकारणात् जनजीवनम् अस्तव्यस्तम्। अपरत्र बिहारराज्ये अपि जलप्लवकारणात् जायमानः जनसङ्घर्षः। असमराज्ये तावत् संघर्षस्थितिः कथञ्चित् न्यूनायते। अधुना वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेन्द्रमोदिनः ऑस्ट्रिया यात्रायाः अवसरे तत्रत्यां राजधान्यां वियना इत्यत्र फेडरल चान्सलरी इत्याख्ये परिसरे भव्यं स्वागतम् अभवत्। ऑस्ट्रिया देशस्य चान्सलर् पदासीनः कार्ल नेहमर इत्येषः अत्युत्साहेन प्रधानमन्त्रिणः अभिनन्दनं कृतवान्। तत्रैव प्रधानमन्त्रिणे गार्ड ऑफ ऑनर इति सम्माननमपि प्रदत्तं गतम्। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् अवसरे फेडरल चान्सलरी इत्यत्र अतिथिपुस्तिकायां हस्ताक्षरम् अपि अकरोत्। वियना इत्यत्र जाते भारत ऑस्ट्रिया प्रतिनिधिमण्डलस्तरीये वार्ताक्रमे तत्र प्रमुखप्रकरणेषु विमर्शः जातः। वार्ताक्रमे भारतीयस्य प्रतिनिधिमण्डलस्य नेतृत्वं प्रधानमन्त्री नरेन्द्र मोदी अकरोत्। अथ ऑस्ट्रिया प्रतिनिधिमण्डलस्य नेतृत्वं तत्रत्यः चान्सलर् पदासीनः कार्ल नेहमर इत्येषः अकरोत्। वार्ताक्रमे द्विपक्षीयसम्बन्धेषु जातायाः प्रगतेः समीक्षणम् अभवत्। अथ च उभावपि देशौ विभिन्नक्षेत्रेषु परस्परं सहयोगसंवर्धनाय चर्चाम् अकुरुताम्। वार्तायाः समानन्तरं प्रकाशिते वक्तव्ये द्वौ अपि नेतारौ द्विपक्षीयसम्बन्धान् इतोपि सुदृढान् कर्तुं स्वीयप्रतिबद्धतां प्रकटितवन्तौ। अत्र अवसरे प्रधानमन्त्री नरेन्द्र मोदी स्वीयाम् ऑस्ट्रिया यात्राम् ऐतिहासिकीं विशिष्टां च सूचितवान्। प्रधानमन्त्री तत्र उक्तवान् यत् परस्परं विश्वासेन हितसाधनेन च देशयोः सम्बन्धाः बलान्विताः भवन्ति। निर्णय लिया है कि संबंधों को स्ट्रैटेजिक दिशा प्रदान की जाएगी। आने वाले दशक के लिए सहयोग का खाका तैयार किया गया है। यह केवल आर्थिक सहयोग और निवेश तक सीमित नहीं है। इंफ्रास्ट्रक्चर विकास, इनोवेशन, रिन्यूएबल एनर्जी, हाइड्रोजन, वाटर एंड वेस्ट मैनेजमेंट, आर्टिफिशियल इंटेलिजेंस, क्वांटम जैसे क्षेत्रों में एक दूसरे के सामर्थ्य को जोड़ने का काम किया जाएगा। दोनों देशों की युवा शक्ति और आइडियाज को कनेक्ट करने के लिए स्टार्टअप ब्रिज को गति दी जाएगी। मोबिलिटी और माइग्रेशन पार्टनरशिप पर पहले से समझौता हुआ है। यह लीगल माइग्रेशन और स्किल्ड वर्कफोर्स की मूवमेंट में सहयोग देगा। सांस्कृतिक और शैक्षणिक संस्थाओं के बीच
आदान प्रदान को बढ़ावा दिया जाएगा। तत्रैव ऑस्ट्रिया देशस्य चांसलर पदासीनः भारतेन सह स्वीयान् ऐतिहासिकसम्बन्धान् उल्लिखितवान्। असौ अन्ताराष्ट्रियस्तरे भारतस्य विशालस्वरूपं प्रशंसितवान्। ऑस्ट्रिया चांसलर कार्ल नेहमर इत्येषः शान्तिस्थापनायै कृतप्रयासेषु भारतस्य मुख्यभूमिकां वर्णितवान्। Our shared objective is to achieve a comprehensive, just and permanent peace in line with the UN Charter. India is an important and influential and creditworthy country. India is the biggest democracy in the world, and therefore India's role, especially for Austria, is more than important when it comes to the peace process and future peace summits. केन्द्रीयः स्वास्थ्यमन्त्री जगत्प्रकाश नड्डा वरिष्ठाधिकारिभिः सह डेङ्गूरोगमालक्ष्य समीक्षोपवेशनं कृतवान्। उपवेशने एतस्मिन् डेङ्गूरोगात् जनसंरक्षणाय अपेक्षितानि सर्वाणि अपि कार्याणि निर्दिष्टानि। सहैव सर्वाणि राज्यानि स्वास्थ्यमन्त्रालयेन प्रकाशिताः आधारभूतसूचनाः पालयेयुः इत्थं निर्देशः कृतः। एतस्मिन् च उपवेशने डेङ्गूरोगसम्बद्धायै सर्वविधसहायतायै सम्पर्कसङ्ख्या अपि प्रकाशितं गता। तावत् स्वास्थ्यमन्त्री जेपी नड्डा डेङ्गूरोगेण अतिप्रभावितराज्यानां स्वास्थ्यमन्त्रिभिः सह उपवेशनं कुर्यात्। स्वास्थ्य मंत्रालय के वरिष्ठ अधिकारियों के साथ मैंने डेंगू के खिलाफ जो स्वास्थ्य मंत्रालय कार्य कर रहा है उसका मैंने रिव्यू किया। आने वाले समय में डेंगू के खिलाफ लड़ने के लिए कैसे स्वास्थ्य मंत्रालय आगे कार्य कर रहा है। इसमें जो विशेष बात है वो यह कि मैंने अधिकारियों को ये निर्देश दिया कि हम डेंगू के प्रिवेंशन के लिए विशेष योजना चला करके सभी स्टेट्स के साथ बातचीत करके प्रिवेंशन कैसे हो सकता है इस पर हमको जोर देने की आवश्यकता है। समय समय पर विभाग ने एडवाइजरीज दी हैं, समय समय पर विभाग ने समय रहते ट्रेनिंग भी कराई है सबकी। दिल्ली मदिरा नीतिगतोत्कोच प्रकरणे पुनरपि आम आदमी पार्टी इत्यस्य अध्यक्षः अथ मुख्यमन्त्रिणः अरविन्द केजरीवालस्य च समस्याः अभिवर्धन्ते। अधुना प्रवर्तननिदेशालयेन एतस्मिन् प्रकरणे नवम् आरोपपत्रं विहितमस्ति, यस्य अनुसारेण मुख्यमन्त्री अरविन्द केजरीवालः 37 आरोपी ख्यापितः अस्ति। अथ आम आदमी पार्टी इति दलम् 38 आरोपि इत्येवं च ख्यापितम् अस्ति। दिल्ली मदिरा नीतिगतोत्कोच प्रकरणेन सह सम्बद्धस्य धनशोधनस्य आरोपेषु नूतनस्य आरोपपत्रस्य अनुसारम् अरविन्द केजरीवालः गोवा निर्वाचनक्रमे उत्कोचोपयोगस्य विषये पूर्वतः अवगतः आसीत्। तस्मिन् च प्रकरणे स्वयं संलग्नः अपि आसीत्। प्रवर्तननिदेशालयस्य आरोपपत्रे अरविन्द केजरीवालस्य आरोपिणः विनोद चौहानस्य च मध्ये व्हाट्सएप इत्यत्र जातस्य संवादस्य विवरणमपि उपस्थापितमस्ति। प्रवर्तननिदेशालयेन दिल्ली मदिरा नीतिगतोत्कोच प्रकरणेन सम्बद्धस्य धनशोधनस्य आरोपविषये पुनरपि नूतनम् आरोपपत्रं विहितमस्ति, यस्मिन् दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः अथ आम आदमी पार्टी इत्येतद् हि दलञ्च मुख्य षड्यन्त्रकारित्वेन समाविष्टे स्तः। एतदालक्ष्य भाजपा इत्येतेन दलेन केजरीवालम् अथ आम आदमी पार्टी इत्येतच्च उद्दिश्य पुनरपि आक्षेपः विधीयमानः अस्ति। बांसुरी स्वराजः तावत् साक्षेपमुक्तवती यत् प्रवर्तननिदेशालयीयस्य आरोपपत्रस्य एतस्य अनन्तरं केजरीवालस्य पार्श्वे एतत् प्रकरणसम्बद्धं मिथ्या वक्तुम् अवसरः न अवशिष्टः अस्ति इति। श्री केदारनाथ धाम्नि भगवतः श्री केदारेश्वरस्य दर्शनेच्छा प्रत्येकं भक्तस्य भवति एव, परं बहुधा विविधकारणैः भक्ताः भगवतः दर्शनं कर्तुं न प्रभवन्ति। एतादृश्यां स्थित्यां भक्तानां समस्यायाः समाधानं शीघ्रमेव भविष्यति, यतः राजधान्यां दिल्ल्यामेव भक्ताः श्री केदारेश्वर महादेवस्य दर्शनं कर्तुं शक्ष्यन्ति।
वस्तुतः दिल्लीस्थिते बुराड़ी क्षेत्रे भगवतः श्रीकेदारनाथस्य मन्दिरं निर्मीयमाणमस्ति। गतदिने अत्यन्तम् उत्साहेन मन्दिरस्य अस्य भूमिपूजनं सुसम्पन्नम्। अतिमात्रं श्रद्धालवः एतस्मिन् आयोजने सहभागिनः अभवन्। अत्रैव आयोजने उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी, केन्द्रीय राज्यमन्त्री अजय टम्टा, श्री निरञ्जनपीठाधीश्वरः, आचार्य महामण्डलेश्वरः, कैलासानन्दगिरिः, अन्ये च बहवः गणमान्याः उपस्थिताः अभवन्। शास्त्रोक्तविधिना मन्त्रोच्चारपूर्वकं च श्रीकेदारनाथमन्दिरस्य भूमिपूजनं तत्र अनुष्ठितं गतम्। भारतस्य जिम्बाब्वे देशस्य च दलयोः मिथः जायमानायाः पञ्चस्पर्धासमन्वितायाः क्रिकेट् क्रीडायाः 20-20 श्रृङ्खलायाः तृतीयायां हि स्पर्धायां ह्यः हरारे क्रीडाङ्गणे भारतीयदलेन जिम्बाब्वे दलं 23 धावनाङ्कैः पराजितम्। तावत् पूर्वं क्रीडता भारतीयदलेन 82 धावनाङ्काः समर्जिताः आसन्। भारतीयदलाय नायकः शुभमन गिल इत्यसौ सर्वाधिकान् 66 धावनाङ्कान् समर्जितवान्। ऋतुराज गायवाड इत्यसौ च तीव्रतरान् 49 धावनाङ्कान् सृष्टवान्। ततः जिम्बाब्वे दलं 83 धावनाङ्कानां लक्ष्यम् अनुसरत् 69 धावनाङ्कान् एव निर्मातुं समर्थम् अभवत्। भारतीय कन्दुकक्षेपकाः अत्र विशेषप्रदर्शनं विहितवन्तः। वाशिङ्ग्टन् सुन्दर इत्येतेन क्रीडकत्रयं बहिष्कृतं। तावत् पञ्चस्पर्धासमन्वितायां क्रिकेट् क्रीडायाः 20-20 श्रृङ्खलायाम् एतस्यां भारतीयदलेन अजेयम् अग्रत्वम् आसादितमस्ति। ध्यानास्पदमस्ति यत् द्वयोः दलयोः मिथः अग्रिमा चतुर्थी च स्पर्धा शनिवासरे क्रीडिता स्यात् इति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।